विश्वस्थितिप्रलयसर्गमहाविभूति वृत्तिप्रकाशनियमा वृत्तिबन्धमोक्षाः यस्या अपाङ्गलवमात्रत ऊर्जिता सा श्रीर्यत्कटाक्षबलवत्यजितं नमामि। ब्रह्मेश शक्ररविधर्म शशाङ्कपूर्व गीर्वाणसन्ततिरियं यदपाङ्गलेशम् आश्रित्य विश्वविजयं विसृजत्यचिन्त्या श्रीर्यत्कटाक्षबलवत्यजितं नमामि। धर्मार्थकामसुमति प्रचयाद्यशेष सन्मङ्गलं विदधते यदपाङ्गलेशम् आश्रित्य तत्प्रणतसत्प्रणता अपीड्या श्रीर्यत्कटाक्षबलवत्यजितं नमामि। षड्वर्गनिग्रहनिरस्त समस्तदोषाः ध्यायन्ति विष्णुमृषयो यदपाङ्गलेशम् आश्रित्य यानपि समेत्य न याति दुःखम् श्रीर्यत्कटाक्षबलवत्यजितं नमामि। शेषाहि वैरिशिवशक्रमनुप्रधान चित्रोरुकर्मरचनं यदपाङ्गलेशम् आश्रित्य विश्वमखिलं विदधाति धाता श्रीर्यत्कटाक्षबलवत्यजितं नमामि। शक्रोग्रदीधितिः माकरसूर्यसूनु पूर्वं निहत्य निखिलं यदपाङ्गलेशम् आश्रित्य नृत्यति शिवः प्रकटोरुशक्तिः श्रीर्यत्कटाक्षबलवत्यजितं नमामि। तत्पादपङ्कजमहासनतामवाप शर्वादिवन्द्यचरणो यदपाङ्गलेशम् आश्रित्य नागपतिरन्यसुरैर्दुरापां श्रीर्यत्कटाक्षबलवत्यजितं नमामि। नागारिरुग्रबलपौरुष आपविष्णोः वाहत्वमुत्तमजवो यदपाङ्गलेशम् आश्रित्य शक्रमुखदेवगणैरचिन्त्यं श्रीर्यत्कटाक्षबलवत्यजितं नमामि। आनन्दतीर्थमुनिसन्मुखपङ्कजोत्तं साक्षाद्रमाहरिमनः प्रियमुत्तमार्थं भक्त्या पठत्यजितमात्मनि सन्निधाय यः स्तोत्रमेतदभियाति तयोरभीष्टम् इति 12 स्तोत्रे 7मोऽध्यायः।